स्वागत है। यदि भवान् अद्यापि अस्माकं चैनलस्य सदस्यतां न कृतवान् तर्हि तत्क्षणमेव सदस्यतां गृह्णीयात्। घण्टी बटनं नुदतु तथा च स्वस्य टिप्पणीं प्रतिक्रियां च लिखतु। यथाशक्ति मित्रैः सह साझां कुर्वन्तु। वयं षड्मासेषु ऑनलाइन कुण्डलिनीराजयोगदीक्षां कुण्डलीसक्रियीकरणं च प्रदामः। नमस्कार मित्राणि, आत्मनः स्थानान्तरणस्य विस्तृतव्याख्यानं मृत्युः शरीरस्य परित्यागः इत्यर्थः इति पूर्वमेव उक्तम्। मृत्युविषये 10 बिन्दवः स्मर्तव्याः सन्ति। आत्मा मूलतः सिद्धः आत्मा इत्यर्थः। अज्ञानकामात् संसारचक्रे फसते। 2 आत्मा अविनाशी। 3 आत्मानः दृश्यमानं भौतिकं शरीरं नाश्यम्। मृत्युः आत्मानः भौतिकशरीरस्य कृते न अपितु आत्मानः कृते भवति। मृत्युः आत्मानः भौतिकशरीरस्य परिवर्तनं न अपितु जीवनरूपपरिवर्तनं भवति। मृत्युः आत्मानं नूतनं शरीरं प्राप्तुं सुलभं करोति। 7 जन्म इत्यर्थः आत्मा नूतनं शरीरं गृह्णाति। आत्मा यदा नूतनं शरीरं गृह्णाति तदा आरभ्य निर्गमनपर्यन्तं यः कालः आत्मानः एकजन्मः एव। नवशरीरप्रतिपत्तिः जन्म उच्यते, शरीरत्यागः मृत्यु उच्यते। जन्मनः कृते मातापितृपरिवारादिपरिवेशः आवश्यकः। मृत्योः अनन्तरं यथा जन्ममरणयोः अन्तरं भवति तथा तस्यैव जीवस्य पुनर्जन्मस्य कालान्तरं भवति। परन्तु तस्मिन् काले जीवः स्वस्य तादात्म्यं न नष्टं सूक्ष्मशरीरे एव तिष्ठति। मुक्तिप्राप्ते एव जीवः स्थायिरूपेण जन्ममरणचक्रप्रभावात् मुक्तः भूत्वा मोक्षानन्दं प्राप्नोति। मृत्योः कालस्य समीपं गच्छति तदा शरीरं पालयन्तः विविधाः प्राणशक्तयः एकस्मिन् स्थाने समाहिताः भवन्ति। जीवनस्य सूक्ष्मशरीरे संगृहीताः इत्यर्थः। अथ म्रियमाणस्य दर्शनं मन्दं भवति, श्रवणशक्तिः विकृता भवति, बाह्यव्यापारः च निवर्तते। एवं कर्मसंस्कारसहितः देवलोकं वा पितृलोकं वा देवलोकं वा पितृलोकं वा सूक्ष्मशरीरं गच्छति इति स्वकर्मानुसारम्। सुकृतैः सह जीवति तदनुरूपं लोकं लभते, दुष्कृतैः सह जीवति चेत् तदनुरूपं पदं प्राप्नोति। एतेषु सर्वेषु लोकेषु कर्मफलं समाप्तं कृत्वा भूमौ पुनः प्रसवः करणीयः। भगवन्तं तु साक्षात्कृतं सदा जन्ममरणविहीनं जीवः इति श्रीकृष्णेन गीतायाम् आश्वासितम्। अब्राह्मभुवना लोकः पुनरावर्तिनोर्जुना मामुपेत्या तु कौन्तेय पुनर्जन्म न विद्याते। गीता अध्याय श्लोक। पृथिवीलोकात् ब्रह्मलोकपर्यन्तं सर्वलोकान् याते अपि जीवः ततः पुनः आगन्तुं भवते, किन्तु मम अस्ति चेत् पुनर्जन्मः नास्ति इति। कर्मफलं भुक्त्वा सद्गुणसम्पन्नो भवेत्, अथवा भूतरूपेण वा अवतरितुं शक्नोति। यदि भूतरूपस्य वा गतं भवति तर्हि पूर्वजन्मने जीवस्य कुटुम्बं मृत्योः अनन्तरं श्राद्धतर्पणादिकं यथायोग्यं करोति, येन जीवः मुक्तिं सौभाग्यं च प्राप्नुयात्। परन्तु यथा गीताया उपर्युक्तश्लोके व्याख्यातं, जीवस्य भौतिकशरीरे पुनः पुनः जन्म भवितव्यं यावत् सः ईश्वरस्य साक्षात्कारं न प्राप्नोति। कर्मफलं भुक्त्वा पुनः इह कामकामनानुसारेण जन्म लभते। अस्मिन् विषये देवी भागवते उक्तम्। पूर्वदेहं परित्यज्य जीवः कर्मावतनुगः नरकं वापि प्रप्नोति स्वकृतेन वै, दिव्यं देहं च सम्प्राप्य यतनादेहमर्थजं भूशक्ति विविधान् भोगं स्वर्गान् न नरकेथान् भोगन्ते च यमोत्पते समयस्तस्य जयते, तदाएव साञ्चतेभ्यः कर्मभ्यः कर्मभिः पुनु योजना वा तं काल। देवी भागवत अध्याय 4। पूर्वशरीरं त्यक्त्वा जीवः कर्मनियमानुसारेण कर्मपरिणामानुसारेण स्वर्गं नरकं वा प्राप्नोति। द्रव्यकामात् उत्पन्नं दिव्यं शरीरं वा उपधाय दुःखं प्राप्नोति। कर्मपरिणामानुसारेण स्वर्गे नरके वा नानाविधानुभवान् अनुभवति। यदा तस्य कर्मपरिणामानुभवस्य भावस्य च समयः आगच्छति, पुनर्जन्म
कालः सञ्चयितकर्मानुसारेण तं कर्मवृक्षं मन्यते। पूर्वजन्मने कृतकर्मानुसारेण तस्य कामनानुसारेण जीवः नवजन्मं गृह्णाति। तस्य अनुकूले परिस्थितौ पुनर्जन्म भवति। अस्य विषये विस्तृतविवरणं छन्दोग्योपनिषदे भगवद्गीतायां च प्राप्यते। स उवाच भोगार्थी मार्गं ब्राह्मणस्य जन्म क्षत्रियजन्म वा वैक्ययोनिजन्म वात या इह कपूय यचेरा अभ्यकोजः युक्तवायं वरं स्वयोनिं नाले इति। छन्दोग्योपनिषद् अध्याय 5 107। तेषु यः कश्चित् अत्र भोगार्थी मार्गं गृह्णाति स ब्राह्मणजन्मं क्षत्रियजन्मं वा वैश्यजन्मं वा रवणीयं योनिं गृह्णीयात् शीघ्रं प्राप्नोति। ये तु अत्र दुःशीलाः दुष्टाचाराः शीघ्रमेव दुर्योनिं श्वजन्मं शूकरजन्मं चण्डालजन्मं वा प्राप्नुवन्ति। आत्मा कथं पुनः शरीरं गृह्णाति। पुनर्जन्मने आत्मा आकाशं वायुः धूमः कुहरः मेघः अन्ते वर्षा इति शरीरं गृह्णाति पृथिवीं प्राप्य। पृथिव्यां मानुषजातेः आहारे वा शरीरे वा एकेन प्रकारेण वा सम्मिश्रः भूत्वा गर्भं वर्धते बालवत् प्रसवम्। कर्मविशिष्टपरिणामानुसारम् आत्मा जरयुजः गर्भात् जातः उभयजा बीजात् जातः स्वदाजः स्वेदजः अण्डजः इति रूपेण जायते ततः शरीरं गृह्णाति। पुनर्जन्मसिद्धान्तस्य कारणेन जीवस्य ये लाभाः प्राप्यन्ते तेषां सारांशः निम्नलिखितरूपेण वक्तुं शक्यते। जन्मजीवने मुक्तिप्राप्तिः सम्भवति इति आश्वासनं जीवः प्राप्नोति। न चैतत्कृतानां धर्मकर्मणां फलं न च मुक्तिप्रयत्नाः वृथा भवन्ति। जीवस्य जन्मनन्तरम् अपि ते निरन्तरं भवन्ति। 2 जीवने आत्मसाक्षात्कारः।